मन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरि ओम्। अद्य पञ्चाङ्गः अस्य श्रीविश्वावसु नाम संवत्सरस्य उत्तरायणे शिशिरऋतौ माघमासे शुक्लपक्षे अद्य द्वितीयातिथौ वासराद्वासरस्तु भौमवासरे अधिदिवसनक्षत्रे श्रवणानक्षत्रे महानक्षत्रे उत्तराषाढानक्षत्रे मकरस्थिते श्रीसूर्ये मकरस्थिते चन्द्रे मिथुनस्थिते देवगुरो मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु सिद्धिनामयोगे बाळवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथे च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।